श्री कामाक्षी स्तोत्रम् कल्पानोकः पुष्पजाल विलसन् नीलालकां मातृकाम् कांतां कंजदलेक्षणां कलिमलप्रध्वंसिनीं कालिकाम् काञ्चीनूपुरहारदां सुभगां काञ्चीपुरी नायिकाम् कामाक्षीं करिकुम्भसन्निभकुचां वंदे महेशप्रियां काशाभां शुकभासुरां प्रविलसत् कोशातकी सन्निभां चंद्रार्कानललोचनां सुरुचिरालंकार भूषोज्ज्वलां ब्रह्मश्रीपति वासवादि मुनिभिः संसेविताङ्घ्रिद्वयां कामाक्षीं गजराजमन्दगमनां वंदे महेशप्रियां ऐं क्लीं सौरितियां वदन्ति मुनयस्तत्त्वार्थरूपां परां वाचाम् आदिमकारणं हृदि सदा ध्यायन्ति यां योगिनः बालां फालविलोचनां नवजपावर्णां सुषुम्नाश्रितां कामाक्षीं कलितावतं सशुभगां वंदे महेशप्रियां यत्पादाम्बुजरेणुलेशमनिशं लब्ध्वा विधत्ते विधिः विश्वं तत्परिपाति विष्णुरखिलं यस्याः प्रसादाच्चिरम् रुद्रः संहरति क्षणात् तदखिलं यन्मायया मोहितः कामाक्षीं अतिचित्रचारुचरितां वंदे महेशप्रियां सूक्ष्मात् सूक्ष्मतरां सुलक्षिततनुं क्षान्ताक्षरैर्लक्षितां वीक्षाशिक्षितराक्षसां त्रिभुवनक्षेमंकरीं अक्षयां साक्षाल्लक्षणलक्षिताक्षरमयीं दाक्षायणीं साक्षिणीं कामाक्षीं शुभलक्षणैः सुललितां वंदे महेशप्रियां ओंकारांगणदीपिकां उपनिषत् प्रासादपारावतीं आम्नायां बुधिचंद्रिकां अघतमः प्रध्वंसहंसप्रभां काञ्चीपट्टनपञ्जरान्तरशुकीं कारुण्यकल्लोलिनीं कामाक्षीं शिवकामराजमहिषीं वंदे महेशप्रियां ह्रीङ्कारात्मकवर्णमात्रपठनात् ऐन्द्रीं श्रियं तन्वतीं चिन्मात्रां भुवनेश्वरीं अनुदिनं भिक्षाप्रदानक्षमां विश्वाघौघनिवारिणीं विमलिनीं विश्वंभरां मातृकां कामाक्षीं परिपूर्णचन्द्रवदनां वंदे महेशप्रियां वाग्देवीति च यां वदन्ति मुनयः क्षीराब्धिकन्येति च क्षोणीभृत्
तनयेति च श्रुतिगिरो याम आमनन्ति स्फुटम् एकानेक फलप्रदां बहुविधाकारास्तनुस्तन्वतीं कामाक्षीं सकलार्तिभञ्जनपरां वन्दे महेशप्रियाम् मायाम् आदिमकारणं त्रिजगतां आराधितां हृद्वयाम् आनन्दामृतवारिराशिनिलयां विद्यां विपश्चिद्धियां मायामानुषरूपिणीं मणिलसन्मध्यां महामातृकाम् कामाक्षीं करिराजमन्दगमनां वन्दे महेशप्रियाम् कान्ताकामदुघाकरीन्द्रगमना कामारिवामाङ्कगा कल्याणी कलितावतारसुभगा कस्तूरिका चर्चिता कम्पातीररसालमूलनिलया कारुण्यकल्लोलिनी कल्याणानि करोतु मे भगवती काञ्चीपुरी देवता कल्याणानि करोतु मे भगवती काञ्चीपुरी देवता काञ्चीपुरी देवता काञ्चीपुरी देवता इति श्रीमत्शंकर भगवतः कृतौ श्रीकामाक्षी स्तोत्रम् संपूर्णम्।